हरिः ॐ भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेमदेवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु आपमापामपः सर्वाः अस्मादस्मादितोमुतः अग्निर्वायुश्च सूर्यश्च सहसञ्च स्करर्धिजा वायवश्वारश्पिपतयः मदीच्चात्मानो अद्रुवः देवीर्भुवनसूवरीः पुत्रवत्वायमे सुता महानाम्नीर्महामानाः महसो महसस्वः देवीः पर्जन्यसूवरीः पुत्रवत्वायमे सुता अपस्न्युष्णिमपारक्षः अपस्न्युष्णिमपारघम् अपघ्रामपचावर्तिम् अपदेवीरितोहिता वज्रम् देवीरजितागुश्च भुवनम् देवसूवरीः आदित्यानदितिम् देवीम् योनिनोर्ध्वमुदीशत शिवा नश्यन्तमा भवन्तु दिव्या आप ओषधयः सुमृडीका सरस्वती मा देव्योमसन्दृशी